ओम नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म

श्री हरी हियोम तत्सत श्रीगुरु भियो नमः हरी हियोम एवरीवन एंड वेलकम तू अनदर सेशन ऑफ गीता योगा टुडे लेटस लर्न स्लोका फिफ्टी फाइव फिफ्टी सिक्स एंड फिफ्टी सेवन एस यूजुअल प्लीज रिपीट व्हेन यू आर हीरिंग पद्माजी के वाइस आफ्टर दैट बट प्लीज बी इन म्यूट श्री Bhagawan भगवान भगवान उवाच उवाच प्रजहाति प्रजहाति यदा यदा कामान कामान सर्वान सर्वान पार्थ पार्थ मनह मनह गतान गतान आत्मनि आत्मनि एव एव आत्मना आत्मना तुष्टः तुष्टः स्थितः स्थितः प्रज्ञः प्रज्ञः तदा तदा उच्यते उच्यते श्री भगवानुवाच श्री भगवानुवाच प्रजहाति यदा कामान् प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः आत्मन्येवात्मना तुष्टः स्थितप्रज्ञ तदोच्यते स्थितः प्रज्ञस्तदोच्यते श्रीभगवानुवाच श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्नेवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते द सुप्रीम लॉर्ड सेड ओ पार्थ व्हेन वन डिस्कर्ड्स ऑल सेल्फिश डिजायर्स एंड क्रेविंग्स ऑफ द सेंसेस दैट टॉरमेंट द माइंड एंड बिकम्स सैटिस्फाइड इन द रियलाइजेशन ऑफ द सेल्फ सच अ पर्सन इज सेड टू बी ಟ್ರಾನ್ಸೆಂಡೆಂಟಲಿ ಸಿಚುವೇಟೆಡ್ ಪರಮಾತ್ಮನು ಹೇಳಿದನು ಓ ಪಾರ್ಥನೆ ಯಾರು ಮನಸ್ಸನ್ನು ಹಿಂಸಿಸುವ ಇಂದ್ರಿಯಗಳ ಎಲ್ಲ ಸ್ವಾರ್ಥ ಆಸೆಗಳನ್ನು ಮತ್ತು ಹಂಬಲಗಳನ್ನು ತ್ಯಜಿಸಿ ಸ್ವರೂಪದಲ್ಲಿ ತೃಪ್ತನಾಗುತ್ತಾನೋ ಅಂತಹವನು ಸ್ಥಿತ ಪ್ರಜ್ಞ ಎಂದು ಹೇಳಲಾಗುತ್ತದೆ दुखेशु दुखेशु अघ्न अनुद्वि मना मना सुखेशु विगत विगत स्पृह स्पृह वीत वीत राग राग भय भय क्रोध क्रोधः स्थित स्थित धीः धीः मुनिः मुनिः उच्यते उच्यते दुःखेष्वनुद्विग्नमनाः दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः सुखेषु विगत स्पृहः वीतरागभयक्रोधः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते स्थितधीर्मुनि रुच्यते, रुच्यते। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगत वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते दुःखेष्वनुद्विग्नमनाः

ದುಃಖದ ನಡುವೆ ಅಚಲವಾಗಿ ಉಳಿಯುತ್ತದೆಯೋ ಯಾರು ಸಂತೋಷಕ್ಕಾಗಿ ಹಂಬಲಿಸುವುದಿಲ್ಲವೋ ಮತ್ತು ಮೋಹ ಭಯ ಹಾಗೂ ಕೋಪದಿಂದ ಮುಕ್ತರಾಗಿರುತ್ತಾರೋ ಅವರನ್ನು ಸ್ಥಿರಬುದ್ಧಿಯ ಮುನಿ ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ यह यह सर्वत्र सर्वत्र अनभिस्नेहह अनभिस्नेहह तत् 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 प्राप्य प्राप्य शुभ शुभ अशुभम अशुभम न न अभिनंदति अभिनंदति न न द्वेष्टि द्वेष्टि तस्य तस्य प्रज्ञा प्रज्ञा प्रतिष्ठिता प्रतिष्ठिता यह सर्वत्रानभिस्नेहः यह सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि नाभिनन्दति न द्वेष्टी तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रास्नेहः तत्तत्प्राप्य शुभाशुभम् यः सर्वत्रानभिस्नेहः स्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता न्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्तत्प्राप्यशुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता

ಯಾರು ಯಾವುದೇ ಪರಿಸ್ಥಿತಿಗೆ ಅಂಟಿಕೊಂಡಿಲ್ಲವೋ ಹಾಗೂ ಅದೃಷ್ಟದಿಂದ ಸಂತೋಷ ಅಥವಾ ಕ್ಲೇಶದಿಂದ ನಿರಾಶೆಗೊಳ್ಳುವುದಿಲ್ಲವೋ ಅವರು ಪರಿಪೂರ್ಣ ಜ್ಞಾನವನ್ನು ಹೊಂದಿರುವ ಋಷಿ ॐ असतोम सद्गमय तमसोम ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्ति शान्तिः मूकं करोति वाचालम् पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु हरि ओम तत्सत्गुभ्यो नम श्रीकृष्णापणमस्तु हरि एव्री एवरीवन एंड थैंक यू फॉर जॉनिंग टुडे धन्यवाद